नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। ന്യൂസ് ഹെഡ്ലൈൻസ് brought to you by സ്ട്രോബെറി, മാംഗോ, മിക്സ്ഡ് ഫ്രൂട്ട്, പൈനാപ്പിൾ എന്നീ രുചികളിൽ ഹാപ്പി ജാംസ്. नौगाम पोलीस् स्थानस्थ विस्फोटः आतङ्काक्रमणं नास्ति इति वार्तांशस्थिरीकरणं। निरीक्षणकाले विस्फोटः प्रवृत्तः इति व्याख्यानं दत्त्वा श्रीनगर आरक्षकाः आपत्ति दिवङ्गतानां संख्या 9 सञ्जातः। केन्द्रीय गृहमन्त्री अमित शाह नौगामं प्रति। आतङ्ककार्याय क्षमा नास्ति। दहली आतङ्क आक्रमण सम्बन्धी उग्रनिर्देशग्रहणाय NIA। अल्हला विश्वविद्यालयात् 3 वैद्याः गृहीताः। वैट् कोळर् आतङ्कजनानां पञ्जीकरणं स्थगनं कारयित्वा भारतीय चिकित्सा परिषत्। इतिहासविजयात् पश्चात् सर्वकाररूपीकरणाय चर्चां कृत्वा NDA। नीतीश कुमार मन्त्रिमण्डले युवकेभ्यः तथा महिला जनेभ्यः च अधिक प्रामुख्यं। प्रतिकूलकाले इण्डी सख्ये मतविस्फोटः। कांग्रेस् दलनेतृत्वं दहल्या। वज्रप्रहारे आघाते भवति RJD। पूर्व देवस्वं समिति सदस्यानाम् उपरि आरोपम् उन्नीय K जयकुमारः देवस्वं समितेः विश्वास्यता विनष्टा जाता इति अङ्गीकृत्य नूतन समिति अध्यक्षः। संघटितरीत्या आचरिते चोरणप्रकरणे दुःखिताः भूत्वा भक्ताः विश्वासोपरि इतः परं षड्यन्त्रः न भवति इति अध्यक्षस्य शपथः। दायित्वं स्वीकृत्य K जयकुमार। पद्मकुमारं सम्बन्धं कृत्वा इतोपि अधिक प्रामाणिकांशाः। सुवर्णं परिवर्तितुं वासोः साकं सख्यरचनां कृत्वा पद्मकुमारः अपि। शङ्करदासेन साकं समिति सदस्येभ्यः अपि चोरणप्रकरणे मुख्य भूमिका निर्णायक अंशान् गृहीत्वा SIT। वास्तविकता ज्ञातुं ED विभागः अपि FIR परिपृष्ट्वा ED विभागः शीर्षन्यायालये। सुरक्षाभीषायां केरल विश्वविद्यालयः अपराधीनाम् अधीनतायां भवति। अधुना विश्वविद्यालयः इति सिण्डिकेट् समिति सदस्याः प्राङ्गणे अशिक्षिताः वसन्ति। रक्षिपुरुषाणाम् अलम्भावाद् राज्यपालाय परितेवनं समर्पितमस्ति समिति सदस्याः। वार्ताः विस्तरेण। IIT मुम्बै हाफ् मारथन् इत्यस्य 7तम समागमे सङ्गीतमाध्यमद्वारा देववाण्याः प्रतिध्वनि स्पन्दः अपि। 2022-2023 संस्थापित IIT बॉम्बे सेण्टर् फॉर् संस्कृत लर्निङ्ग् इत्यस्य 2022-2023 नवम्बर् मासस्य 2 दिनाङ्के प्रचलित IIT बॉम्बे हाफ् मारथन् इत्यस्य 7तमस्तरे आसीत्। संस्कृतेः तथा सर्गात्मकतायाः च प्रचोदनात्मकः भावः। अत्र सङ्गीतद्वारा भवति संस्कृतपठनं। विशदांशान् प्रति। नवम्बर् मासस्य 2 दिनाङ्के प्रचलित IIT बॉम्बे हाफ् मारथन् इति कार्यक्रमे 600पर्यन्तं जनाः भागिनः आसन्। प्रोज्वलितवेदिका संस्कृत अध्ययनकेन्द्रस्य संस्कृतसङ्गीत बैण्ड् सहस्रमुखेषु संस्कृतम् आस्वादकान् आकर्षितवन्तः। सहस्रनागरिकेषु संस्कृतम् इत्यासीत् कार्यक्रमस्य लक्ष्यम्। कलालय सम्रम्भम् इव प्रारब्धं संस्थाकार्यम् अधुना मुम्बै महानगर्यां महती संस्कृतभाषा प्रस्थानमिव प्रेरणादायकः समभवत्। प्रस्थानस्य महत्तरं लक्ष्यं ललितं भवेत् चेदपि सङ्गीतं भवति। सङ्गीतं सम्भाषणं तुष्ट्या पठनम् एवं संस्कृतं जीवदायकं सक्रियात्मकम् अनुभववेदीं कर्तुमस्ति अस्य कार्यक्रमस्य चिन्तनम्। अस्य उपाधि सङ्गीतमेव इत्यतः सङ्गीतद्वारा संवदनेन संस्कृतं कालातीतमिव परम्परायाः तथा युवत्वस्य च मिथः सेतुः इव स्थास्यन्ति नितान्तम् इत्यत्र सन्देहः नास्ति। भावोऽयं परम्परायाः ऊर्जदायकं पुनरुज्जीवनमेव इति असोसियेट् डीन् संस्कृतभाषाप्रेमी प्रोफेसर्
നീരജ് കുംഭകർണ അഭിപ്രയതി സ്മ. How many of you here? Atra kati janaah Sanskritena bhashanam kartum vaktum ichanti. How many of you would like here to speak in Sanskrit and be cool and trendy? Come and talk to us. Our boards are here somewhere here and there. So go and scan the QR code and join this movement of Sahasra Mukheshu Sanskritam. अस्मिन् चिन्तने स्वकीयं मतं प्राकट्य केन्द्रस्य फैकल्टी उपदेष्टा प्रोफेसर् जयदीप जोशी अवोचत् यद् IIT बॉम्बे क्याम्पस् मध्ये यदा संस्कृतप्रतिध्वनिं प्रस्फुरति तदा तद् नवीनतायाः स्पन्दनं वहति इति. पौराणिकी भवेत् किन्तु अत्याधुनिकी सङ्केतिकां वितार्य नित्यनूतना इव सक्रियात्मकतया जीवदायिकी भवति भाषा इयं. संस्कृत अध्ययनकेन्द्रद्वारा पाठपुस्तकात् देववाणीं जीवदायकं कर्तुं सङ्गीतकथा सम्भाषणांशद्वारा निरन्तरं प्रयत्नं प्रचलति इति IIT बॉम्बे पूर्वछात्रः तथा संस्कृत अध्ययनकेन्द्रस्य स्थापककार्यकर्ता डॉक्टर AS प्रसाद अवोचत्. संस्कृतश्री एण्टर्प्रैसस् इत्यस्य संस्थापकः डॉक्टर श्रीहरि गोकर्णकर्, संस्कृत अध्ययनकेन्द्रस्य मुख्यशिक्षकः प्रणव गोगडे च कार्यक्रमे सन्निहितौ आस्ताम्. संस्कृतं भूतकालस्य अवशिष्टपत्रं नैव, वर्तमानकालस्य तथा भाविनिकालस्य च ताळबोधः भवति. आनीयमत्स्यादीशनैकान् गच्छावरे हट्टं वेसावे हट्टे जनस्य नेत्रे त्वामवेक्षेते पारो किमर्थं करोषि नाट्यं गच्छाव हट्टं रे. प्रस्थानस्य भागं भवितुम् इच्छुकः भवेत् तर्हि सम्पर्कः करणीयः. IITB sanskritcell@gmail.com. वार्तादलं जनम्. अद्य जनजातीय गौरव दिवस भवति. समरवीर्यस्य प्रसारणं कृत्वा देशीय अवबोधं संसृष्ट धीर देशाभिमानी बिर्सा मुण्डनः 50तम जयन्ती. अस्य स्मृति प्रति भारतीयानां हृदयेषु देशस्नेहस्य दीप्तस्मरणाः प्रस्फुरन्ति इत्यत्र नास्ति सन्देहः. स्वतन्त्रता संग्रामस्य समुज्ज्वलम् अध्यायं भवति बिर्सा मुण्डा. वैदेशिकशक्तीन् प्रति गरिल्ला युद्धं कृत्वा प्राणत्यागं कुर्वन् अवसरे केवलं 25 वर्षीयः आसीत् बिर्सा. आङ्ग्लेय प्रशासकान् तथा वर्णविभेदं विरुध्य मध्यभारतीय गोत्रवर्गजनानां मध्ये समुद्धृतः तारकः आसीत् अयम्. अधुनातन झार्खण्ड राज्ये उलिहत् ग्रामे मुण्डा गोत्रे 75-18 शतके नवम्बर् 15 दिनाङ्के आसीत् बिर्सस्य जननं. वनक्षेत्रेषु गोत्रवर्गजनानां खुन्दकटि नामक कार्षिकशैलीं परिवर्तनं कृत्वा जमीन्दारी शासनं विधत्तः आङ्ग्लेय प्रशासकाः. नियन्त्रणस्य प्रत्याह्वानवत् साम्राज्यत्वं विरुध्य गोत्रवर्गवनवासी जनानाम् आयोजनम् अकरोत् बिर्सा. वनवासी जनानां परम्परागतशैलीं विरुध्य ब्रिटिश् सर्वकारः वननियमं विधत्तः. अस्य प्रतिरोधकाले केवलं 19 वर्षीयः आसीत् बिर्सा. धर्मपरिवर्तनरुणद्धिं कृत्वा परिवर्तितान् स्वधर्मानयनाय च बिर्सा पद्धत्यासूत्रणम् अकरोत्. मिशनरी आक्रमणान् समानशैल्यां प्रतिरोधाय प्रयत्नम् अकरोत्. 99-88 शतके अनुचरान् अनुभवी जनान् च डोबारी कन्दरे सम्मिल्य आङ्ग्लेय प्रशासनं समाप्तं स्वीय प्रशासनं जातमिति प्रख्यापयत् बिर्सा. परं राञ्ची बूण्डी प्रदेशेषु गुप्ताक्रमणानि प्रवृत्तानि. डोबारी शैलप्रदेशं परितः ब्रिटिश् सैन्यं व्यूहरचनाम् अकरोत्. अनेकाः मृताः अभवन्. 900 फेब्रुवरी 3 दिनाङ्के बिर्सा निबद्धो जातः. आङ्ग्लेय प्रशासकः बिर्साय विषम् अदात्. प्रसराणुरोगबाधया मृत्युम् अभवदिति ख्यापनया मृतशरीरम् अज्ञातस्थले दाहयत्. बिर्सा मुण्डा जन्मदिने अद्य भारतं जनजातीय गौरव दिवसं समाचरति. वार्तादलं जनम्. वार्ता संस्कृतम् अत्र सम्पद्यते. अग्रिमवार्ता संस्कृतं परश्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां. शुभं भूयात्.